भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवांस्तनूभिः व्यशेम देवहितं यदायुः। ॐ स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्दधातुः। ॐ शान्तिः शान्तिः शान्तिः। ॐ नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि। त्वमेव केवलं कर्तासि। त्वमेव केवलं धर्तासि। त्वमेव केवलं हर्तासि। त्वं सर्वं खल्विदं ब्रह्मासि। त्वं साक्षादात्मासि नित्यम्। ऋतं वच्मि सत्यं वच्मि। अव त्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानम् अवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवअधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयः त्वं चिन्मयः त्वं ब्रह्ममयः त्वं सच्चिदानन्दरूपः त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो अनलो ननिलो नभः त्वं चत्वारि वाक्पदानि। त्वं गुणत्रयातीतः त्वं अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं नित्यमुक्तो निरञ्जनः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णु त्वं रुद्रः त्वं इन्द्रः त्वं अग्निस्त्वं त्वं वायुः त्वं सूर्यः त्वं चन्द्रमा त्वं ब्रह्मा भूर्भुवः स्वरोम्। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परः अर्धेन्दुलसितं तारेण ऋद्धम् एतत्त्वं मनुस्वरूपम्। गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्च अन्त्यरूपम् बिन्दुरु उत्तररूपम् नादः सन्धानम् समिहिता सन्धिः। एषा गणेशविद्या गणकऋषिः निच्रित गायत्री छन्दः गणपतिदेवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितम्। भक्तानुकम्पिनं देवं जगत्कारणम् अच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम्। एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्तेस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। एतदथर्वशीर्षं योधीते स ब्रह्मभूयाय कल्पते स सर्वविघ्नैर्न बाध्यते स सर्वतः सुखमेधते। सायमधियानो दिवसाकृतं पापं नाशयति प्रातरधियानो रात्रीकृतं पापं नाशयति सायं प्रातप्रयुञ्जानो पापोपविधूयते सर्वत्राधियानो अविघ्नो भवति धर्मार्थकाममोक्षं च विन्दति। इदम् अथर्वशीर्षं शिष्याय द्रविणेन देयम् यो यदि मोहाददास्यति स पापीयान् भवति। सहस्रावर्तनात् यं यं काममधीते तं तं अनेन साधयेत्। अनेन गणपतिम् अभिषिञ्चति स वाग्मी भवति। चतुर्थ्यां मनसा जपति स विद्यावान् भवति।
इत्यथर्वणवाक्यम् ब्रह्माद्यावर्णम् विद्यात् न बिभेति कदाचन यो दूर्वाङ्कुरैः यजति स वैश्रवणोपमो भवति यो लाजैर्यजति स यशस्वी मेधावी भवति यो मोदकसहस्रैः यजति स वाञ्छितफलम् अवाप्नोति यः आज्यसमिद्धाभिर्यजति स सर्वं लभते अष्टौ ब्राह्मणान् सम्यग् गृह्य हविष्यै भोजयित्वा सूर्यवर्चस्वी भवति सूर्यगृहे महानद्यां प्रतिमासन्निधो वा जप्त्वा सिद्धमन्त्रः भवति महाविघ्नात् महादोषात् महापापात् प्रमुच्यते स सर्वविद् भवति य एवं वेद इत्युपनिषत् अथर्ववेदीय गणदत्योपनिषत् समाप्ता।